भवति चंद्रमा वा बाम्बुस्त्वं पुष्पवाहन प्रजावाहन वसुमान भवति एवं वेदा योपमायदनं वेदा आयदनवान् भवति अग्नि वा अपमायदनं आयदनवान् भवति आपो वै अग्नेरायदनं आयदनवान् भवति एवं वेदा योपमायदनं वेदा आयदनवान् भवति वायुर्वा अपमायदनं आयदनवान् भवति यो वायोरायदनं वेदा आयदनवान् भवति आपो वै वायोरायदपामायदनं वेदा आयदनवान् भवति अमुष्यदपन्नपामायदनम् आयदनवान् भवति यो मुष्यदपदहायदनम् आयदनवान् भवति आपो वा अमुष्यदपदहायदनम् आयदनवान् भवति एवं वेदा योपमायदनं वेदा आयदनवान् भवति चंद्रमा वा अपमायदनम् आयदनवान् भवति यच्चन्द्रमसहायदनम् आयदनवान् भवति एवं वेदा योपमायदनं वेदा आयदनवान् भवति आपो वै नक्षत्राणामायदनम् आयदनवान् भवति एवं वेदा योपमायदनं वेदा आयदनवान् भवति वज्जन्यो वा अपमायदनम् आयदनवान् भवति आपो वै वज्जन्यस्यायदनं वेदा आयदनवान् भवति एवं वेदा योपमायदनं वेदा आयदनवान् भवति संवत्सरो वा अपमायदनम् आयदनवान् भवति यस्संवत्सरस्यायदनम् आयदनवान् भवति आपो वै संवत्सरस्यायदनम् आयदनवान् भवति एवं वेदा योऽप्सुनावं प्रतिष्ठितां वेदा प्रत्येव प्रतिष्ठति गौरीमिमाय सलिलानि दच्छत्येकपदे त्ववदे सा सदस्वदे अष्टावदे नववदे बभूषे सदष्टाक्षरा परमे व्योमन् त्वामिरण्यवरणामरिणीं स्वर्णरजरस्तजाम् चन्द्रामिरण्मयलक्ष्मीं जादवे त्वमहावह तामहावगजादवेदालक्ष्मीं मणपगामिनीम् यस्यां हिरण्यं विन्देयं कामस्त्वं पुरुषानगम् अश्वभोरारथमध्यामस्ति नादप्रबोधिनीं श्रियं देवी मुगवये श्री मा देवी सुरदा कां स्वस्मितां हिरण्यप्रागारां आद्रां ज्वलन्तीं दृष्टां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्वामिगो भग्वे श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्ते श्रियालोकां वृणे आदित्यवर्णे तव सोदिजादो वनस्परिशोद बिल्वः दस्य बलानि दन्तमायान्द्रया च भाग्या अलक्ष्मी वैदुमान् देवसग कीर्त्यच्च मणिहासग प्रादुर्बोधोऽस्मि राशिवं सर्वभूतानां स्वामिगो भग्वे श्रियम् मनसत्काममाघोरिं वासदज्ञमसि मगे पशूनां रूपमन्यस्य मयि स्त्री स्त्रियदां यसग गड्डमे वासय मे गुले आद्रां पुष्करिणीं पुष्टिं स्वर्णां हेममालिनीं सूर्यां हिरण्मयलक्ष्मीं जादरण्यं प्रबोधं गो दास्योऽस्वान् विन्देयं पुरुषानगम् मगादेवेश विद्मगे विश्वभज्जिन्यै च धीमगे धन्नो लक्ष्मी प्रचोदयादे श्रीवच्च समायुषमारोग्यमाभीदा शोभामानं मगीयते धान्यं धनं वसुं बहुवर्धलाभं सततं वच्चरं दीर्घमायुः ॐ शन्नो मित्र संवरुणः शन्नो भवद्वर्यमा शन्न इन्द्र बृहस्पतिः शन्नो विश्वरुरुग्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि
त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि, ऋदं वदिष्यामि, सद्यं वदिष्यामि, तन्माहमवदो तद्वक्तारमवदो, अवदु माम् अवदु वक्तारम्। ओम शांति शांति शांति। शन्नो मित्र संवरुणः, सन्नो भवद्वरियमा, सन्नो इंद्रा प्रगस्पतिः, सन्नो आवीन वक्तारम्। ओम शांति शांति शांति। श्रीनावदे जमस्तुमा विद्विषावगैः। ओम शांति शांति शांति। नमो वाचे याचो दिदा सानो दिदा दस्ती वाचिव्य मंत्रवदिन बरादुं आगम रुदिन मंत्रग्रुद मंत्रवदिन बरादुं वैश्वदेवीं वाचमुद्यासकं सुस्तिन्यां अवंदु सोमाये पितरोण मदंतों। ओम शांति शांति शांति। ओम दक्षं योरावृणिमगे गादुं दे संयुगस्पदे। ओम शांति शांति शांति। यानि गानी सा बाबानी जन्मंत्र कृतानी सा दानी दानी विनयच्छन्ति पदे पदे। पापोगम पापकर्माणां पापस्मा पापसंभवा अन्यरस्य मगेश्वरः मगेश्वरी। कुलदेवताभ्यो इष्टदेवताभ्यो नमो नमः। मंत्रपुष्पाञ्जलिं समर्पयामि अनन्तकोटि नमस्कारं कुर्यादे। Thank you.